ॐ श्रीगणेशाय नमः। अथ श्री शनिभार्या एवं शनिस्तोत्रम्। यः पुरा राज्यभ्रष्टाय नलाय प्रददौ किल स्वप्ने सौरिः स्वयं मन्त्रं सर्वकामफलप्रदं क्रोडं नीलाञ्जनप्रख्यं नीलाजीमुतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने। य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः। सौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरिः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कङ्काली कलहप्रिया कलही कण्टकी चापि अजा महिषी तुरङ्गमा। नामानि शनिभार्याय नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुखसौभाग्यं वर्धते। यः पुरा राज्यभ्रष्टाय नलाय प्रददौ किल स्वप्ने सौरिः स्वयं मन्त्रं सर्वकामफलप्रदं क्रोडं नीलाञ्जनप्रख्यं नीलाजीमुतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने। य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः। सौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरिः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कङ्काली कलहप्रिया कलही कण्टकी चापि अजा महिषी तुरङ्गमा। नामानि शनिभार्याय नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुखसौभाग्यं वर्धते। यः पुरा राज्यभ्रष्टाय नलाय प्रददौ किल स्वप्ने सौरिः स्वयं मन्त्रं। सर्वकामफलप्रदा। क्रोडं नीलाञ्जनप्रख्यां नीलाजीमुतसन्निभां छायामार्तण्डसम्भूतं नमस्यामि शनैश्चराम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने। य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः। सौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरेः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कङ्काली कलहप्रिया कलही कण्टकी चापि अजा महिषी तुरङ्गमा। नामानि शनिभार्याय नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुखसौभाग्यं वर्धते। यः पुरा राज्यभ्रष्टाय नलाय प्रददौ किल स्वप्ने सौरिः स्वयं मन्त्रं सर्वकामफलप्रदं। क्रोडं नीलाञ्जनप्रख्यां नीलाजीमुतसन्निभां छायामार्तण्डसम्भूतं नमस्यामि शनैश्चराम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने। य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः। सौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरेः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कङ्काली कलहप्रिया कलही कण्टकी चापि अजा महिषी तुरङ्गमा। नामानि शनिभार्याय नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुखसौभाग्यं वर्धते। यः पुरा राज्यभ्रष्टाय नलाय प्रददौ किल स्वप्ने सौरिः स्वयं मन्त्रं सर्वकामफलप्रदं। क्रोडं नीलाञ्जनप्रख्यां नीलाजीमुतसन्निभां छायामार्तण्डसम्भूतं नमस्यामि शनैश्चराम्। ॐ नमोऽर्कपुत्राय शनैश्चराय। निहारवर्णाञ्जननीलकाय। स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने। य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः। शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः। सौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरिः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कङ्काली कलहप्रिया। कलही कण्टकी चापि अजा महिषी तुरङ्गमा। नामानि शनिभार्याय नित्यं जपति यः पुमान्। तस्य दुःखा विनश्यन्ति सुखसौभाग्यं वर्धते। यः पुरा राज्यभ्रष्टाय नलाय प्रददौ किल। स्वप्ने सौरिः स्वयं मन्त्रं सर्वकामफलप्रदं। क्रोडं नीलाञ्जनप्रख्यं नीलाजीमुतसन्निभं। छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय। स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने। य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः। शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः। सौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरिः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कङ्काली कलहप्रिया। कलही कण्टकी चापि अजा महिषी तुरङ्गमा। नामानि शनिभार्याय नित्यं जपति यः पुमान्। तस्य दुःखा विनश्यन्ति सुखसौभाग्यं वर्धते।